ॐ श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्य गुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वैदिकीप्रक्रिया इति प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे चतुर्थस्य अध्यायस्य प्रथमः पादः प्रवृत्तः, क्षन्तव्यः प्रथमः पाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं, रात्रेश्चाजसौ इति पठितं। तत्र रात्रिशब्दात् ङीप् स्यात् अजस् विषये छन्दसि इति सूत्रस्य अर्थः दृष्टः। रात्रि व्यख्यदायति इति पठितं। रात्रि इति उदाहरणं साधितं। ततः तत्र उक्तं लोके तु कृदिकारादिति ङीषि अन्तोदात्तः, ततः नित्यं छन्दसि इति सूत्रं पठितं। बह्वादिभ्यश्छन्दसि विषये नित्यं ङीष् इति सूत्रस्य अर्थः दृष्टः। बह्वीषु हित्वा इति नित्यग्रहणम् उत्तरार्थम् इति उक्तं। ततः भुवश्च इति सूत्रं पठितं। ङीष् स्यात् छन्दसि भु एतस्मात्, नाम भु इति यस्य अन्ते भवति तस्मात्। विभ्वी प्रभ्वी इति पठितं। ततः विप्रसंभ्योड्वसंज्ञायामिति डुप्रत्ययान्तं सूत्रे अनुक्रियते। उत इति अनुवृत्तेः इत्युक्तम्। उङादेशस्तु सौत्रः इति चोक्तम्। ततः वार्तिकं पठितं। मुद्गलात् छन्दसि लिच्च इति। ङीषो लित्वम् आनुक् चागमः एतेन भवति। इन्द्रवरुण इत्यादि सूत्रे इदं वार्तिकं पठितं भवति इति अस्माभिः ज्ञातमासीत्। लित्स्वरः रथीरभून् मुद्गलानि इति, मुद्गलानि इति रूपम् आनुकि ङीषि च पठितं। ततः दीर्घजिह्वी च छन्दसि इति सूत्रेण दीर्घजिह्वी इति उदाहरणं साधितं। संयोगोपधत्वादप्राप्तो ङीष् विधीयते इति तत्र सूत्रस्य अर्थः दृष्टः। आसुरी वै दीर्घजिह्वी देवानां यज्ञवाट्, दीर्घजिह्वी इति उदाहरणं साधितं। ततः अग्रिमं सूत्रं पठितं। कद्रुकमण्डल्वोश्छन्दसि ऊङ् स्यात्। कद्रु इति शब्दात् कमण्डलु इति शब्दात् च ऊङ् इति भवति इति पठितं। कद्रूश्च वै कमण्डलूः इति उदाहरणं साधितम्। अत्रैव वार्तिकम् अन्यत् पठितं। तत्र गुग्गुलुमधुजतुपतयालूनामिति वक्तव्यम् इति। गुग्गुलूः, मधूः, जतूः, पतयालूः एषु सर्वेषु अपि उदाहरणेषु अस्माभिः ऊङ् इति प्रत्ययः दृष्टः। ततः उक्तम् अव्ययात्यपु, नाम स्मारितं, त्यप् विधिः स्मारितः, प्रत्ययः स्मारितः। ततः सूत्रं पठितम्। आविष्ट्यस्योपसङ्ख्यानं छन्दसि, आविष्ट्य इत्यस्य उपसङ्ख्यानं वेदे क्रियते। आविष्ट्यः वर्धते इति उदाहरणं दृष्टं। ततः तत्र छन्दसि ठञ् इति सूत्रं पठितं। तस्य अर्थः दृष्टः। वर्षाभ्यष्टकोपवादः, स्वरे भेदः, वार्षिकम् इति उदाहरणं तत्र पठितं। नाम ठकः अपवादः ठञ् इति भवति, स्वरे भेदो भवति, ङित्स्वरः प्रकृते भवति। ततः सूत्रं पठितं। वसन्ताच्च ठञ् स्यात् छन्दसि इति।
एवं खलु। तर्हि तत्र आम् शैषिके अर्थे अयमपि ठञ् भवति। वासन्तिकम् इति उदाहरणं साधितं। ततः हेमन्ताच्च इति उदाहरणं साधितम् इति सूत्रं पठितं। छन्दसि ठञ् नाम हेमन्त इति शब्दात् छन्दसि ठञ् इति प्रत्ययः भवति। हैमन्तिकं ततः उक्तं योगविभाग उत्तरार्थः शौनकादिभ्यश्छन्दसि णिनिः प्रोक्ते अर्थे इति पूर्वं पठितः णिनिः अत्र प्रोक्ते अर्थे स्मारितः। छाणोरपवादः शौनकेन प्रोक्तमधीयते शौनकिनः वाजसनेयिनः छन्दसि किं शौनकीया शिक्षा इति पठितम्। ततः अग्रे सूत्रं पठितं द्व्यचश्छन्दसि विकारे मयट स्यात् शर्मयं बर्हिः यस्य पर्णमयी जुहुः इति अत्र शर्मयं पर्णमयी इति रूपद्वयं साधितम्। औत्सर्गिकस्य अणं प्रबाध्य प्रकृते मयट् प्रवृत्तः औत्सर्गिकम् अणं प्रबाध्य। ततः अस्माभिः सूत्रं पठितं नोतवद्वर्ध्रबिल्वात् इति उकारवान् यः शब्दः वर्ध्र यः शब्दः बिल्व इति शब्दः च तेभ्यः तत्र मयट् न भवति इति सूत्रस्य अर्थः दृष्टः। मौञ्जं शिक्यं वर्ध्रं चर्म तस्य विकारः वार्ध्रीरज्जुः बैल्वो यूपः इमानि उदाहरणानि साधितानि। ततः सभायायः इति पूर्वं पठितं सूत्रं तद्धितेषु स्मारितम् अत्र। ततः सूत्रं पठितं ढश्छन्दसि नाम छन्दसि सभाशब्दात् ढप् प्रत्ययः भवति। अतः सभेयः इति रूपं तत्र साधितं। तत्र साधु इत्यादि अर्थेषु अयं प्रत्ययः पठितः। ततः भवेच्छन्दसि इति सूत्रं पठितं। सप्तम्यन्ताद् भवार्थे यत् इति प्रत्ययः भवति। मेध्याय च विद्युत्याय च मेधायां भवं विद्युतिभवम् इति तत्र रूपद्वयम् अस्माभिः साधितं। ततः तत्र उक्तं यथा यथं शैषिकाणाम् अणादीनां घादीनां चापवादो यं यत् पक्षे तेऽपि भवन्ति सर्वविधीनां छन्दसि वैकल्पिकत्वात् तद्यथा मुञ्जवान्नाम पर्वतः तत्र भवः मौञ्जवतः सोमस्य इव मौञ्जवतस्य भक्षः मौजवतस्य इति जातमस्ति। तत्र पुस्तके वस्तुतः ञकारस्यापि अपेक्षा वर्तते, सः तत्र योजनीयः। ततः उक्तम् आचतुर्थसमाप्तेश्छन्दोऽधिकारः इति नाम वेदविषये अग्रे वक्ष्यते चतुर्थस्य समाप्तिं यावत्। ततः पाथो नदीभ्यां ड्यण् इति सूत्रं पठितं। पाथस् इति शब्दात् नदी इति शब्दात् च ड्यण् इति प्रत्ययः भवति। पाथ्यः नाद्यः इति उदाहरणद्वयम् अस्माभिः साधितं। तत्र तमुत्वा पाथ्यो वृषा चनो दधीतनाद्यो गिरो मे इमानि एतदुदाहरणद्वयं तत्र पठितं। ततः पाथसि भवः पाथ्यः इति पाथ्य इति शब्दस्य नद्यां भवः नाद्यः इति नाद्य इति शब्दस्य च व्युत्पत्तिः ग्रन्थकारेण अत्र उक्ता। ततः एतावान् विषयः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। तत्र मौञ्जमिति मुञ्जशब्दादौत्सर्गिकोण् वार्ध्रीति वर्ध्रशब्दादौत्सर्गिकोण् टिड्ढाण इति ङीप् ढश्छन्दसि सप्तम्यन्तात् सभाशब्दात् ढस्साद्भर्थे अणादीनां चेति तत्र भवः इति प्राप्तानां पाथो नदीभ्यां सप्तम्यन्ताभ्याम् आभ्यां भवार्थे ड्यण् स्यात् पाथसीति पाथो जलं कबन्धमुदकं पाथः इत्यमरात्
पाथोऽन्तरिक्षन् इति वृत्तिः इति एतावत् पर्यन्तः व्याख्याभागः अस्माभिः प्रकृते पठितः। अयं वैदिकप्रक्रिया इति प्रकरणस्य चतुर्थस्य अध्यायस्य प्रथमः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। इदानीं तावत् चतुर्थस्य अध्यायस्यास्य द्वितीयः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अग्रिमं सूत्रं पठनीयमस्ति। अग्रे सूत्रं भवति एवम्। अग्रे सूत्रं भवति वेषन्तहिमवद्भ्यामण् इति। वेषन्तहिमवद्भ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। अण् इति प्रथमान्तं भवति। वेषन्तश्च हिमवच्च। वेषन्तहिमवन्तौ ताभ्यां वेषन्तहिमवद्भ्याम् एवं विग्रहः अत्र अवगन्तव्यः। ततः प्रकृतसूत्रं प्रति भवे छन्दसि इत्यतः भवे छन्दसि इति सूत्रम्, अपि च तत्र साधु इत्यतः तत्र ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतानि च सूत्राणि अत्र अनुवर्तन्ते। अग्रे किमुक्तं भवे, तत्र भवः इत्येतस्मिन् अर्थे प्रकृते वेषन्त अपि च हिमवत् इति आभ्यां प्रातिपदिकाभ्याम् अण् इति प्रत्ययः भवति इति अर्थः भवति। व्याख्याता कथयति वैषन्तीभ्य इति वैषन्तीभ्यः स्वाहा हैमवतीभ्यः स्वाहा। तत्र व्याख्याता कथयति विषेर्झच् नाम विषधातोः झच् इति भवति, तस्य झकारस्य अन्तादेशं कृत्वा वेषन्त इति सिद्ध्यति इति कथयति। ततः वेषन्ते भव इत्येतस्मात् ङिप् प्रत्यये सति क्षन्तव्यं सप्तम्यन्तात् वेषन्तहिमवद्भ्यामण् इत्यनेन सूत्रेण अण् इति प्रत्ययः भवति। वेषन्त अण्। ततः आदिवृद्धिः भवति वैषन्त अकारस्य लोपः भवति वैषन्त। वेषन्तः पल्वलम् इति कथयति। पल्वलम् इति भवति वेषन्तस्य अर्थः। तत्र भवाः अपि वैषन्त्यः इति। तत्र याः भवाः ताः अपि वैषन्त्याः भवन्ति। क्षन्तव्यं, तत्र भवाः अपाः वैषन्त्यः अपाः इति कथनमस्ति, वैषन्त्यः भवन्ति। तर्हि अस्तु, वैषन्त इति अण्णन्ततया आगतं खलु। अण्णन्ततया यदि आयातं तर्हि टिड्ढाणयद्वयसज इत्यनेन ङीप् भवति वैषन्ती इति शब्दः सिद्धः भवति। तस्य पञ्चमी विभक्तेः क्षन्तव्यं चतुर्थी विभक्तेः बहुवचने वैषन्तीभ्यः स्वाहा। स्वाहा योगे तत्र नमस्वस्ति स्वाहा स्वधालम्बषड्योगाच्च इत्यनेन सूत्रेण चतुर्थी विभक्तिः भवति इति भावः। हैमवतीभ्यः स्वाहा। हिमवत इति शब्दात् प्रकृते हिमवती भव इति विग्रहे सति हिमवत् इति सप्तम्यन्तात् वेषन्त हिमवद्भ्यामण् इत्यनेन अण् भवति। हेमवत् आदिवृद्धिः हैमवत् हैमवता इति भवति। स्त्रीत्वविवक्षायाम् अण् अण्णन्तत्वात् ङीप् क्षन्तव्यं स्त्रीत्वविवक्षायां ङीप् आदिवृद्ध्यादिकं तु अणमाश्रित्य भवति। अतः हैमवती इति शब्दः सिद्धः भवति। ततः विभक्तिकार्ये कृते हैमवतीभ्यः इति रूपम् अत्र सिद्धं भवति इति एतावान् विशेषः अस्मिन् सूत्रे प्रकृते भवति। सूत्रमस्ति अग्रे स्रोतसो विभाषाड्यद्यौ इति। स्रोतसः इति पञ्चमी विभक्तेः एकवचनं भवति। स्रोतस् इति शब्दस्य विभाषा इति प्रथमान्तं भवति। द्यद्यौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। तत्र
ड्यत् च ड्यश्च ड्यड्यौ प्रत्यये द्वयमस्ति। ड्यत् इति एकः प्रत्ययः अस्ति, ड्य इति च अपरः प्रत्ययः वर्तते। ततः भवे छन्दसि इति तत्र इति च अनुवर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतच्च अनुवर्तते। तत्र प्राग्धितीयाधिकारे इदं वर्तते। तत् प्राग्धिताद्यत् इत्यनेन औत्सर्गिकः अण अपि चकारात् भवति, तदेव उच्यते पक्षे यत्। विभाषा इत्युक्तं खलु। ड्यत् ड्य एतद्वयं तु विकल्पेन भवति। तर्हि विकल्पे एकः पक्षः यः अस्ति तस्मिन् पक्षे यत् इत्येव भवति इति भावः। सम्यक्। अग्रे च कथयति। ड्यड्योस्तु स्वरे भेदः। ड्यति सति तित्वात् तत्र तन्नाम तित्स्वरः प्रवर्तते। तित्स्वरविषये वयं विस्तरेण अग्रे पठिष्यामः। तित्स्वरितम् इति भवति वस्तुतः। स्वरितस्वरः प्रवर्तते इति भावः। ततः आम् उदाहरणं पश्यामः। स्रोतसि भवः स्रोत्यः इति। स्रोतस् ड्यत् अथवा ड्य उभयोः ड्य अवशिष्यते, उभयोः य इत्येव अवशिष्यते। स्रोतस् इत्यस्य तु तदेव ड्यतः ड्यस्य वा डित्वात् अस् इति टिभागस्य लोपः भवति। स्रोत्य स्रोत्य इति भवति। ड्यड्यौ एवं। य प्रत्ययपक्षे तु स्रोतस्यः इति भवति। पक्षे यत् इत्युक्तं खलु, अतः अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता। सकर्भसयूथ सयूथ मूले समग्रं सूत्रं पठामः। सकर्भसयूथ सनुताद्यन् इति अस्ति। तत्र सगर्भसयूथसनुतात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। यन् इति च प्रथमान्तं भवति। सगर्भश्च सयूथश्च सनुतञ्च समाहारद्वन्द्वः भवति। सगर्भसयूथसनुतं तस्मात् सगर्भसयूथसनुतात् भवे छन्दसि तत्र ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति च अनुवर्तते। तत्र सूत्रार्थः भवति सगर्भ इति सयूथ इति सनुत इति शब्दात् च भवार्थे यन् इति अयं नित् अस्ति प्रत्ययः। यन् इति प्रत्ययः भवति सप्तमी समर्थात् सर्वस्मादपि अस्मात् प्रातिपदिकात् इति भावः। तत्र व्याख्याता किं कथयति पश्यामः। अर्तिगृभ्यां भन् तत्र अर्तिगृभ्यां मन् नाम भन् इति उच्यमानमस्ति। नाम गर्भ इति शब्दविषये इदमुच्यमानं वर्तते। तत्र नाम गृधातोः भन् इति प्रत्ययः भवति चेत् गर्भः इति शब्दः सिद्धः भवति। गिरति गीर्यते वा गर्भः इति व्युत्पत्तिः दर्श्यते भन् प्रत्ययान्ततया। यूथ शब्दस्य व्युत्पत्तिं कथयति। युता भवन्त्यस्मिन् इति यूथं। नाम यस्मिन् युताः भवन्ति तत् यूथम् इत्युच्यते। एवं खलु। तिथ पृष्ठ यूथ गुप् प्रोधाः इति क्थन् प्रत्ययान्तः निपातितः। एवं खलु।
उणादिषु इति चिन्तयामि। दीर्घोऽपि निपातनादेव इति क्व यूथ इति शब्दे। सम्यक्। ततः अस्तु, एतत्तु सगर्भसयूथ सनुत इत्यादि शब्दानां व्युत्पत्तिविषये चर्चितम्। उदाहरणं पश्यामः। अनुभ्राता सगर्भ्यः इति उदाह्रियते। तत्र तद् सगर्भे भवः इति विग्रहः भवति। सगर्भ इति सप्तम्यन्तात् सगर्भसयूथसनुताद्यन् इत्यनेन यन् इति प्रत्ययः भवति। सगर्भ यस्य च इत्यनेन अकारलोपः भवति। सगर्भ सगर्भ्य विभक्तिकार्ये कृते सगर्भ्यः इति रूपं सिद्धं भवति। सयूथशब्दस्य शब्दसम्बद्धम् उदाहरणं पश्यामः। अनुसखा सयूथ्यः प्रकृते सयूथ इति शब्दात् यन् इति प्रत्ययः भवति। अकारस्य लोपे सति सयूथ्यः यस्य च इत्यनेन अकारलोपः भवति। अनुसखा सयूथ्यः इत्युक्तम्। अग्रे यो नः सनुत्य उत वा जिघत्नुः इति उदाह्रियते। सनुत्यः इति प्रयोगः अत्र साध्यते। सनुते भवः इति विग्रहे सति सनुता इति सप्तम्यन्तात् सगर्भसयूथसनुताद्यन् इत्यनेन यन् इति प्रत्ययः भवति। सनुत्य क्षन्तव्य सनुत यस्य चेति अकारलोपः सनुत्य इति रूपं सिद्धं भवति। सगर्भसयूथसनुत नुतिर्नुतं। नुत शब्दस्य अर्थः नुतिः नमस्कारः इति भवति। नपुंसके भावेक्तः नाम नुत इति शब्दे सनुत इत्यत्र यः नुत् इति प्रयुक्तः वर्तते तत्र नपुंसके भावेक्तः इत्यनेन क्तप्रत्ययः भवति इति। ततः कथयति सगर्भादयस्त्रयोऽपि कर्मधारयाः इति। तत्र व्याख्याता अपि कथयति कर्मधारया इति समानश्चासौ गर्भश्च तत्र भवः सगर्भ्यः इति विग्रहः। एतादृशः विग्रहः अत्र ज्ञेयः। अतः कर्मधारय्ये एते वर्तन्ते इति भावः। अस्तु, समानस्य छन्दसि इति सः उक्तानाम् उदाहरणानां विग्रहे तत्र समानशब्दः इति वस्तुतः भवति। समानः गर्भः तत्र समान इत्यस्य तदेव तत्र सूत्रेण समानस्य छन्दसि इत्यनेन समान इति शब्दस्य स्थाने सः इति आदेशः भवति। ततः भवार्थे अयं यन् प्रत्ययः भवति यः एतेन सूत्रेण विहितः वर्तते इति भावः। यतोपवादः यत् इति यः तित् वर्तते तस्य तितः अयम् अपवादः यन् भवति इति भावः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रे सूत्रं प्रदत्तं दृश्यते तुग्रात् घन् इति। ततः पूर्वं मूले एकः विषयः उक्तः खलु। गतसूत्रे यतोपवादः इत्युक्तं खलु। तदपि व्याख्याता अपि कथयन्नस्ति। यतोपवादः भवेच्छन्दसि प्राप्तस्य नाम भवेच्छन्दसि इत्यनेन प्राप्तस्य यतः अयम् अपवादः भवति इति उच्यते। सम्यक्। अस्तु, तुग्रात् घन् इति आरब्धवन्तः स्मः। तुग्रात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। घन् इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। आम्, तत्र तदेव भवेच्छन्दसि इति सूत्रं तत्र साधुः इत्यतः तत्र इति च अनुवर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। आम्, कः अर्थः सूत्रस्य इति चेत् मूले तु उक्तं भवेऽर्थे पक्षे यदपि एवं खलु।
तर्हि विभाषा इत्यस्यापि अत्र सम्बन्धः अस्ति इति अवगन्तव्यं न वा? तथा चेत् सूत्रार्थः भवति नाम तुग्र इति शब्दात् सप्तम्यन्तात् भवार्थे घन् इति प्रत्ययः भवति। घन् इत्यस्य घ इति अवशिष्यते, नकारस्य इति संज्ञा भवति। ततः प्रकृते उदाह्रियते आवह शमं वृषभं तुग्र्यासु इत्यस्ति, एवं खलु? परन्तु घ इति यदि वर्तते तर्हि तु घकारस्य स्थाने आयनयिनीयः फडजघां प्रत्ययादीनाम् इत्यनेन सूत्रेण इयादेशः खलु स्यात्। तस्यापि उदाहरणमस्ति एव, अग्रे उच्यमानमस्ति। पुस्तके पश्यामः चेत् तुग्र्यास्त्विति शाखान्तरे तुग्र्यासु इति साध्यते। शाखान्तरे एवमपि पाठः दृश्यते। तुग्र इति शब्दात् घन् इति तस्य घ इति अवशिष्यते। तत्र आयने यीनीयः इत्यनेन घस्थाने इयादेशः, यस्य इत्यनेन अकारलोपः तुग्र्य। अदन्तलक्षणे टापि सति तुग्र्य इति प्रयोगः तत्र भवति सिद्धः, एवं खलु? अतः तुग्र्या इति शब्दस्य सप्तमी विभक्तेः बहुवचने तुग्र्यासु इति रूपं भवति। तत्र यत् प्रत्यये सति तु पूर्वमुदाहृतं ग्रन्थे आवह शमं वृषभं तुग्र्यासु। तुग्रशब्दात् यत् तस्य य अवशिष्यते, यस्य चैतन्येन अकारलोपः तुग्र्या। अत्रापि अदन्तलक्षणे टापि ततश्च सप्तमी विभक्तेः बहुवचने तुग्र्यासु इति रूपं भवति। अग्रे कथयति मूले धनाकाशयज्ञवरिष्ठेषु तुग्रशब्दः इति वृत्तिः। काशिकायाम् एते अर्थाः तुग्रशब्दस्य उक्ताः वर्तन्ते। धनम् इति भवति, आकाशम् इति भवति, यज्ञः इत्यपि अर्थः भवति, वरिष्ठः इति चापि अर्थः तुग्रशब्दस्य भवति। ततः अस्मिन् सूत्रे तावानेव विशेषः भवति। अग्रिमं सूत्रं पश्यामः। साक्षात् अव्यवहितम् अग्रे सूत्रद्वयं पठ्यमानं वर्तते। व्याख्यातापि इङ्गितं करोति अग्राद्यत्। अग्राद्यत् इति सूत्रे द्वे पदे स्तः। अग्रात् इति पञ्चम्यन्तं, यत् इति प्रथमान्तं। भवे छन्दसि तत्र ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च विषयाः अत्र अनुवर्तन्ते। ततः सूत्रार्थः ज्ञेयः यत् सप्तम्यन्तात् प्रातिपदिकात् अग्र इत्यस्मात् भवार्थे यत् इति प्रत्ययः भवति। सम्यक्। तत्र अग्र य, अग्र इत्यत्र यः अकारः वर्तते तस्य लोपः भवति अग्र्य, अग्र्या, एवं खलु? उदाहरणं तु अग्रिमं सूत्रं पठित्वैव वक्ष्यते। पश्यामः। व्याख्याता कथयति भवे छन्दसि इत्येव सिद्धे घादिभिः बाधः मा भूति इति यद् विधीयते इति। अग्रिमम् अपि सूत्रं घच्छौ च इति। घश्च छश्च घच्छौ इतरेतरयोगद्वन्द्वः भवति। च इति अव्ययपदं भवति। अग्राद्यत् इत्यतः अग्रात् इत्यनुवर्तते। भवे छन्दसि इति सूत्रं तत्र साधु इत्यतः तत्र इति च अनुवर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः सम्बध्यन्ते। कः अर्थः इति चेत् अग्र इत्यस्मात् शब्दात् भवार्थे घ प्रत्ययः छ प्रत्ययः च भवति इति।
तर्हि एवं चेत् अग्रशब्दात् यत् प्रत्ययः घ प्रत्ययः छ प्रत्ययः इति प्रत्ययत्रयम् अत्र सम्पन्नं भवति। तत्र उदाह्रियते अधुना अग्रे भवः अग्र्यः इति यप्रत्ययान्तस्य उदाहरणम्, अग्रे भवः अग्र्यः इति घप्रत्ययान्तस्य उदाहरणम्, अग्रे भवः अग्रीयः इति छप्रत्ययस्य उदाहरणं। यथा यथं प्रकृते आयनेयिनीयः फडघजगां प्रत्ययादीनाम् इत्यनेन सूत्रेण क्रमशः यत् यत् इति प्रत्ययः तस्य स्थाने तु आदेशः नास्ति, घ स्थाने इ आदेशः, छ स्थाने च इ आदेशः अवगन्तव्यः। ततः अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रम् अधुना पश्यामः। समुद्राभ्रात् खः इति भवति अग्रिमं सूत्रं। समुद्राभ्रात् इति पञ्चमी विभक्तेः एकवचनं भवति, घः इति प्रथमान्तं भवति। समुद्रश्च अभ्रश्च समुद्राभ्रं तस्मात् समुद्राभ्रात् इति भवति अत्र समाहारद्वन्द्वः, पञ्चमी विभक्तेः एकवचनं। घः इति प्रथमान्तं भवति। भवे छन्दसि तत्र ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। ततः व्याख्याता कथयति समुन्दतीति समुद्रः स्फायितञ्चिति रक्, नाम औणादिकः रक् इति प्रत्ययः प्रकृते भवति। अपो बिभर्ति इति अभ्रं मूलविभुजादित्वात् कः क्व अभ्र इति शब्दे इति भावः। सम्यक् प्रकृते सूत्रार्थः भवति सप्तम्यन्तात् समुद्र इति शब्दात् अभ्र इति शब्दाच्च अथवा प्रातिपदिकात् भवार्थे घ इति प्रत्ययः भवति। व्याख्याता अग्रे कथयति अभ्रसमुद्रादिति वक्तव्ये समुद्राभ्रादित्युक्तिः पूर्वनिपातस्य अनित्यत्वज्ञापनार्थः इति। एवं खलु, यतः अभ्र इति अल्पाच् अपि वर्तते, अपि च अजाद्यदन्तम् अपि अस्ति। अतः अल्पाचतरम् अजाद्यदन्तम् इत्यादि पूर्वनिपातः द्वन्द्वे यः विहितः वर्तते तस्य पूर्वनिपातस्य अनित्यत्वं सूत्रकारेण इत्थं प्रकृते ज्ञाप्यते। सम्यक् इति विशिष्टः विचारः अत्र कृतः। उदाह्रियते समुद्रिया अप्सरसो मनीषिणं समुद्रियाः इति प्रयोगः अत्र साध्यते। समुद्रशब्दात् घप्रत्ययः तस्य इयादेशः भवति समुद्र इय, भत्वात् अकारः लुप्यते समुद्रिय विभक्तिकारे अदन्तलक्षण टाप् स्त्रीलिङ्गे वा नैव, स्त्रीलिङ्गे व अदन्तलक्षणे टापि सति बहुवचने समुद्रियाः इति प्रयोगः सिद्धः भवति। अभ्रशब्दस्य उदाहरणं वर्तते नानदतो अभ्रियस्येव घोषाः। तर्हि तत्र अभ्रशब्दात् प्रकृतसूत्रेण घप्रत्ययः तस्य यादेशः यस्य चैतन्येन अकारलोपः अभ्रिय विभक्तिकारे कृते सति अभ्रियः इति प्रयोगः तत्र सिद्धः भवति। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे तत्र सूत्रम् अधुना पठामः। सूत्रं भवति तत्र व्याख्याता इङ्गितं करोति बर्हिषि। मूलं पश्यामश्चेत् तत्र सूत्रं भवति बर्हिषि दत्तम् इति। तत्र बर्हिषि इति सप्तमी विभक्तेः एकवचनान्तं भवति। बर्हिषि इति शब्दस्य दत्तम् इति प्रथमान्तं भवति। प्रकृते इदं साक्षात् अव्यवहितं
गतसूत्रात् अग्रिमं सूत्रं भवति। आम्, नाम प्राग्हिताद्यतिथि औत्सर्गिकः यदेव भवति अत्र इति उच्यमानं वर्तते। पश्यामः, मूले कथयति खलु, प्राग्हिताद्यत् इत्येव बर्हिष्येषु निधिषु प्रियेषु इति। बर्हिष् इति शब्दात् यत् इति प्रत्ययः भवति, तस्य य इति अवशिष्यते, बर्हिष्य। ततः यत् प्रत्ययः बर्हिष्य इति शब्दे सति क्षन्तव्यः। बर्हिष्य इति यदन्तः सिद्धः खलु, सप्तमी विभक्तेः बहुवचने बर्हिष्येषु इति सिद्धं भवति। व्याख्याता कथयति तत्र भवः इति निवृत्तं बर्हिशब्दात् दत्तम् इत्यस्मिन् अर्थे यत् प्रत्ययः भवति। बर्हिष्येति बृंहतेर्नलोपश्च इति इस् प्रत्ययान्तः बर्हिस् तस्मात् यत्, नाम बर्हिस् शब्दः उणादिषु यथा अस्माभिः साधितः तद्विषये इदम् अत्र उच्यमानं वर्तते। एवं खलु इति अत्र यत् प्रत्ययस्य सम्बन्धविशेषे उक्तवान् व्याख्याता। अग्रिमं सूत्रमधुना पश्यामः। व्याख्याता इङ्गितं करोति दूतस्य। मूले तत्र सूत्रं पठामश्चेत् दूतस्य भागकर्मणि इति भवति सूत्रं। दूतस्य इति षष्ठीविभक्तेः एकवचनं भवति। भागकर्मणि इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति। भागश्च कर्म च भागकर्मणि। सम्यक्। प्राग्हिताद्यतिथि यत् सम्बध्यते, अपि च छन्दसः तु अयं विषयः अस्ति एव। तत्र भवे छन्दसिति आपादसमाप्तिं यावत् भविष्यत्येव इति तु उक्तमेव। सम्यक्। ततः भागकर्मणि इत्यत्र विग्रहः भागश्च कर्म च, तदपि अवधेयं। सम्यक्। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र सम्पद्यन्ते। व्याख्याता कथयति सूत्रार्थः। ततः पूर्वं मूले भागशब्दस्य अर्थः अपि उक्तं। भागोंशः, भाग इति शब्दस्य अंश इति अर्थः भवति। एवं खलु। व्याख्याता कथयति दूतशब्दात् षष्ठीसमर्थात् भागे कर्मणि च अभिधेये यत् प्रत्ययः स्यात्। सम्यक्। अग्रे च कथयति भागे तस्येदमित्यणि प्राप्ते वचनं, नाम इदं वचनं यद्वचनं नाम यत् प्रत्ययस्य वचनं क्रियते इति भावः। कर्मणि तु दूतवणिभ्यां च इति औपसङ्ख्यानिके ये नाम ये प्रत्यये ये दूत्यमिति नाम दूत्यमित्यादि नाम इत्यादि रूपं भवति। दूतस्य भागः दूत्यः, दूतस्य कर्म दूत्यं। सम्यक्। एकत्र पुल्लिङ्गता अपरत्र नपुंसकलिङ्गता भवति। एवं खलु। अतः दूत्यः दूत्यम् इति रूपद्वयमत्र भवति। मूले तु दूत्यमिति एकमेव उक्तं वर्तते। भागार्थे तु पुल्लिङ्गे अस्माभिः स्वयं तद् पुल्लिङ्गे व्यवहर्तव्यम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति रक्षो यातूनां जननी। व्याख्याता तु रक्षो यातूनाम् इति एतावदेव कथयति। तत्र मूले पश्यामश्चेत् रक्षो यातूनां हननी इति वर्तते। तत्र रक्षो यातूनाम् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। हननी इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। यत् प्रत्ययस्य सम्बन्धः वर्तते भवेत् छन्दसि इत्यतः छन्दसि इत्येतस्य च सम्बन्धः प्रकृते वर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतच्च सर्वमत्र अनुवर्तते। ततः किं कथयति व्याख्याता पश्यामः। षष्ठी बहुवचनान्ताभ्यां प्रकृते पञ्चम्यर्थे षष्ठी वर्तते इत्यपि समर्थव्यं व्यत्ययेन।
षष्ठी बहुवचनान्ताभ्यां रक्षस यातु शब्दाभ्यां रक्षश्च यातुश्च रक्षो यातु एवं खलु षष्ठी बहुवचनान्ताभ्यां रक्षस यातु शब्दाभ्यां हननी इत्यस्मिन्नर्थे यत् स्यात् इति सम्यक् बहुवचने अत्र विग्रहः कर्तव्यः रक्षांसि च यातवश्च रक्षो यातवः तेभ्यः तेषां रक्षो यातूनाम् एवं रीत्या सम्यक् हननी इत्यस्मिन् अर्थे यत् इति प्रत्ययः भवति इत्युच्यते किम् उदाहरणं याते अग्रे रक्षस्य तनुः याते अग्ने रक्षस्य तनुः नैव रक्षस्या तनुः इत्यस्ति तद्विषये यद्यपि अग्रे वदिष्यति व्याख्याता परन्तु उदाहरणम् एकवारं साधयामः ततः परं व्याख्यायां कृतान् विचारान् अपि पठिष्यामः तर्हि रक्षस् इति षष्ठ्यन्तात् रक्षस्या इति रूपं साधनीयमस्ति रक्षसां हननी इति विग्रहः अत्र द्रष्टव्यः रक्षस् इति शब्दात् यत् इति प्रत्ययः प्रकृतसूत्रेण रक्षस्या अदन्तलक्षणे टापि सति रक्षस्या तनोः इत्यस्य विशेषणं भवति इदं पदम् अतः तनु इति शब्दः अत्र स्त्रीलिङ्गे इति कृत्वा रक्षस्या इत्यपि स्त्रीलिङ्गे भवति यातव्या इति उदाहरणान्तरं स्यात् मम पुस्तके मूले इदम् उदाहरणं न दृश्यमानमस्ति यातव्या इति तत्र यातूनां हननी इत्येतस्मिन् विग्रहे यातु इति शब्दात् यत् प्रत्ययः यातु य ओर्गुणः इत्यनेन गुणः भवति यातो य वान्तो इ प्रत्यये इत्यनेन अवादेशः भवति यातव् य यातव्या अदन्तलक्षणे टापि सति यातव्या इति अपि रूपम् अत्र अवगन्तव्यम् अधुना व्याख्याता किं कथयति इति पश्यामः रक्षेरसुनि नाम रक्ष इति धातोः असुन् प्रत्यये रक्षः इति शब्दः सिद्ध्यति इति भावः कमि तनिमनि इत्यादीनां यातेस्तुन् यातु शब्दस्य एतेन तुन् प्रत्यये सति यातु शब्दश्च सिद्धः भवति उणादिप्रत्यये साधितं यातु शब्दः रक्षशब्दपर्यायः नाम रक्षस् इति शब्दः यस्मिन् अर्थे प्रयुज्यते तस्मिन् अर्थे एव यातु शब्दः अपि प्रयुज्यते इति भावः कथयति न च विरूपाणामपि समर्थानाम् इत्येकशेषः स्यादिति वाच्यम् इति न वक्तव्यं पूर्ववार्तिकं पठितं खलु नाम अर्थः समानः अस्ति विरूपता वर्तते अतः एकशेषः भवेत् खलु कथयति बह्वार्थाभिधायि स्वरूपवचनेन सूत्रस्य भिन्नार्थत्वात् नाम शब्दानां बहवः अर्थाः अपि भवन्ति खलु अतः समानः एव अर्थः ग्राह्यः इत्यपि नास्ति अतः बह्वर्थाभिधायि स्वरूपवचनेन सूत्रस्य भिन्नार्थत्वात् नाम सूत्रे शब्दानाम् अत्र अन्यः अर्थः ग्राह्यः समानः एव अर्थः इति नास्ति यातु शब्दः बहुषु अर्थेषु प्रयोक्तुं शक्यते रक्षः इत्यस्मिन्नेव अर्थे भवति इति नास्ति अतः कृत्वा प्रकृते तत्र विरूपाणामपि एकशेषः वक्तव्यः इति नियमः नोपतिष्ठते इति भावः अग्रे कथयति रक्षस्येति तद् मूले अस्माभिः उदाहरणं दृष्टं खलु रक्षस्या इति उदाहरणं साधितं खलु कथयति हन्यते अनया सा हननी रक्षसां हननी इत्यस्य विग्रहः उच्यमानः अस्ति हन्यते अनया इति एवं यातव्या नाम यातव्या इत्यपि उदाहरणम् अवगन्तव्यं बहुवचनं स्तुतिवैशिष्ट्यज्ञापनाय स्तुतिवैशिष्ट्यस्य ज्ञापनाय प्रकृते बहुवचनं प्रयुक्तं वर्तते इति भावः बहूनां रक्षसां हनने हि स्तुतिः प्रतीयते एवं खलु राक्षसाः इति भावः रक्षसशब्दवाच्यः ततः अस्मिन् सूत्रे एतावानेव विशेषः अग्रिमसूत्रं प्रति इङ्गितं करोति
व्याख्याता रेवति जगति मूलं पश्यामश्चेत् रेवति जगति हविष्याभ्यः प्रशस्ये इति भवति सूत्रं। तत्र रेवति जगति हविष्याभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं पदं भवति। प्रशस्ये इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। रेवती च जगती च हविष्याश्च रेवति जगति हविष्याः ताभ्यः रेवति जगति हविष्याभ्यः इतरेतरयोगद्वन्द्वः प्रकृते भवति। ततः तत्र यदधिकारत्वात् यत् प्रत्ययस्य प्रसङ्गः अपि च छन्दसि भवेत् छन्दसि इत्यतः छन्दसि इत्यस्य च सम्बन्धः वर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बध्यन्ते। सम्यक्। प्रशस्ये इति सप्तमी विभक्तेः एकवचनान्तमित्युक्तमेव। ततः प्रशंसनं प्रशस्यम् इति कथयति व्याख्याता। व्याख्याता सूत्रार्थमपि कथयति प्रपूर्वात् नैव प्रशंस्य इत्येतस्य अर्थं नाम व्युत्पत्तिं कथयन् अस्ति। प्रपूर्वकात् शंसु नाम शंसु धातुः वर्तते, शंसु स्तुतौ इत्यस्मात् भावे क्यप् भावार्थे प्रकृते क्यप् प्रत्ययः भवति इति अर्थः। तदाह प्रशंसने इति प्रशंसने यत् स्यात् नाम रेवति जगति हविष्य एभ्यः प्रातिपदिकेभ्यः प्रशंसने अर्थे प्रशंस्ये अर्थे गम्यमाने यत् इति प्रत्ययः भवति छन्दसि वेदे। ततः अग्रे उदाहरणं साधनीयं वर्तते। रैः अस्यास्तीति रेवति व्युत्पत्तिं दर्शयति। रै शब्दान् मतुप् छन्दसीरः इति वत्वं मकारस्य वकारः भवति। रयेर्मतौ बहुलम् इति सम्प्रसारणम् अतः रे इति जायते। उगितत्वान् ङीप् नक्षत्रे गौरादित्वान् ङीष् एतावत्पर्यन्तं रेवती इति शब्दस्य व्युत्पत्तिः उक्ता। सम्यक्। जगत् शब्दस्य विषये अपि कथयन् अस्ति। जगत् शब्दात् वर्तमाने जगति इति शब्दस्य व्युत्पत्तिं कथयति। वर्तमाने इत्यनेन शत्रुवद्भावात् उगितश्च इति ङीप् जगति इति सिद्ध्यति। ततः हविष्य इति शब्दविषये कथयति। हविषे हिता हविष्या उगितत्वाद्यत् तासां प्रशंसनं हविष्यम्। हविष्य इति प्रयोगः साधितः खलु, परन्तु ततः पूर्वम् इतोपि रूपद्वयं वर्तते खलु। एकं तु रेवत्यं। तर्हि रेवती इति शब्दात् यत् इति प्रत्ययः भवति। यस्य चेति एतद्वारा ईकारस्य लोपः भवति। रेवत् य रेवत्य विभक्तिकार्ये कृते सति रेवत्यम् एवमेव। आम् वस्तुतः रैः रेवत्यम् इत्यत्र रेवतीनां प्रशंसनम् इति अर्थः भवति। कस्य? रेवत्यम् इत्येतस्य। जगतीनां प्रशंसनं जगत्यं, हविष्यायाः प्रशंसनं हविष्यं। तर्हि जगति एतस्मात् यति सति अलोपे च सति जगत्यं, हविषा इत्यस्मात् यति सति आलोपे च हविष्यम् इति रूपं सिद्धं भवति। तदेव कथयन् अस्ति व्याख्याता अपि तासां प्रशंसनं हविष्यम्। यस्य इति लोपे कृते हलो यमायमि लोपः इति यलोपः हविष्यशब्दविषये कथयन् अस्ति। सम्यक्। इति अयं विशेषः प्रकृतसूत्रे भवति। अग्रिमं सूत्रमधुना पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। असुरस्य स्वम् इति असुरस्य इति षष्ठीविभक्तेः एकवचनं वर्तते। स्वम् इति तु प्रथमान्तं वर्तते। प्राग्हितात्यति इति यत् इति प्रत्ययः प्रकृते वर्तते।
भवे छन्दसि इत्यतः च छन्दसि इति अनुवर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः प्रकृते सम्बध्यन्ते। आम्, व्याख्याता कथयति असुरशब्दात् षष्ठीसमर्थात् स्वम् इत्येतस्मिन् अर्थे यत् स्यात्। षष्ठीसमर्थात् इति अर्थः कुतः लब्धः इति भवन्तः जानीयुः। समर्थानां प्रथमाद्वा इत्यत्र विस्तरेण सह विचारः प्रकरणस्य आरम्भे अस्माभिः कृतः आसीत्। सम्यक्। स्वम् इत्येतस्मिन् अर्थे असुर्यम् इति खलु साध्यते। असुराणां स्वम् इति विग्रहे सति असुर इति शब्दात् असुरस्य स्वम् इति यत् प्रत्ययः भवति, यस्य चेति अकारलोपः असुर्यम्, असुर्य इति शब्दः भवति, विभक्तिकार्ये कृते असुर्यम् इति सिद्ध्यति। सम्यक्। व्याख्याता कथयति न सुरः असुरः सुरप्रतिपक्षी अथवा असेरुरच् न उभयथा व्युत्पत्तिः प्रदर्श्यमाना अस्ति तेन। अस्यते वा असुरः तस्य स्वम् असुर्यम्। सम्यक्। मूले मन्त्रांशः दत्तः अस्ति खलु, असुर्यं देवेभिर्धायि विश्वम् इति। अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। मायायामण्। तत्र मायायाम् इति सप्तमी विभक्तेः एकवचनान्तं भवति। अण् इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र आम्, मायायां सत्यम्। असुरस्य स्वम् इति अनुवर्तते। छन्दसि इति च सम्बध्यते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतच्च अत्र अनुवर्तते। मीयते अनया इति माया असदर्थप्रकाशनशक्तिः। असदर्थस्य प्रकाशनस्य काचित् शक्तिः माया इत्युच्यते। विस्तरेण मायाशब्दस्य ज्ञानाय दर्शनानि अपि पठनीयानि। माङः औणादिकः यः क्व माया इति शब्दे तस्यां वाच्यायाम् असुरशब्दात् अण् स्यात् पूर्वसूत्रापवादः। नाम मायार्थे गम्यमाने नाम यतं प्रबाध्य अण् प्रकृते भवति इति भावः। एवं खलु। किम् उदाह्रियते? आसुरी माया। असुराणां माया इति विग्रहे सति असुर इति शब्दात् अण् भवति, आदिवृद्धिः भवति। आसुर इति शब्दः भवति अण्णन्तलक्षणः ङीप्। केन? टिड्ढाणै द्वयसजदघ्नै इत्यादिना। अतः आसुरी इति रूपं सिद्धं भवति। तदेव व्याख्याता कथयन् अस्ति टिड्ढाण इति ङीष्। सम्यक्। इति अयं भवति विशेषः एतत् सूत्रगतः। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रिमसूत्रं प्रति इङ्गितं करोति तद्वा नासा। मूले सूत्रं पश्यामश्चेत् तद्वा नासामुपधानो मन्त्र इतीष्टिकासु लुक्चमतोः। सम्यक्। पदपरिचयं प्राप्नुमः। तद्वान् इति प्रथमाविभक्तेः एकवचनान्तं भवति तद्वत् शब्दस्य। तद्वान् आसाम्। आसाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति इदम् इति शब्दस्य स्त्रीलिङ्गे। उपधानः प्रथमान्तं पदं भवति। मन्त्रः प्रथमान्तं भवति। ततः इति अव्ययं भवति। इष्टकासु इति सप्तमीविभक्तेः बहुवचनान्तं भवति। लुक् इति प्रथमान्तं च इति अव्ययं मतोः इति षष्ठ्यन्तं भवति। समीचीनम्। यत् इति प्रत्ययः सम्बध्यते। भवे छन्दसि इत्यतः छन्दसि इत्येतस्य सम्बन्धः वर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतच्च सर्वमपि अत्र सम्बध्यते।
इत्यस्ति। सूत्रार्थः न कृतः वर्तते, अस्माभिः स्वयं सूत्रार्थः अवगन्तव्यः वर्तते। व्याख्याता कथयन् अस्ति, पश्यन्तु। मत्वन्तात् प्रथमासमर्थात् आसाम् इति षष्ठ्यर्थे यत् स्यात्। सम्यक्। मत्वन्तं पदमपेक्षितम्, एवं खलु। प्रथमान्तता च तस्य अपेक्षिता। पुनः अर्थः कः? आसाम् इति अर्थः। आसाम् इति षष्ठ्यर्थे, आसाम् इति षष्ठी अस्ति खलु, यत् प्रत्ययः भवति, यत् प्रथमा समर्थम् उपधानः मन्त्रश्चेत् स भवति। एवं खलु। यत् प्रथमा समर्थम् उपधानः सः मन्त्रः यदि भवति तर्हि, तद् उदाहरणे इतोपि स्फुटीभविष्यति। यत् तदासाम् इति निर्दिष्टम् इष्टकाः चित्ताः भवन्ति, मतोश्च लुक् भवति इति एतावन्ति कार्याणि अत्र भवन्ति। नाम यस्य मन्त्रस्य उच्चारणद्वारा उपधानम् अर्थात् स्थापनं कर्तव्यं वर्तते। केषां स्थापनम् इति चेत् इष्टकानां स्थापनं, यज्ञवेदी या भवति तस्याः निर्माणार्थं सः उपधानमन्त्रः इत्युच्यते। तादृश उपधानमन्त्रसमानाधिकरणात् प्रथमासमर्थात् मतुबन्तात् प्रातिपदिकात् षष्ठ्यर्थे यत् प्रत्ययः भवति इति सूत्रस्य अर्थः भवति। अपि च यदि षष्ठ्यर्थे इष्टकाः निर्दिष्टाः भवन्ति तर्हि, अपि च मतुप् प्रत्ययस्य लुगपि भवति इत्यपि विषयः अस्ति वेदविषये गम्यमाने। अतः बहवः विषयाः युगपतेन सूत्रेण उच्यमानाः सन्ति। एते सर्वेपि युगपत् मनसि निधाय उदाहरणे बुद्धिः कर्तव्या। सम्यक्। उदाहरणवाक्यं प्रति इङ्गितं करोति व्याख्याता। कथयति वर्चस्वान् इति। मूले पश्यामः, मन्त्रांशं पठामः। वर्चस्वानुपधानो मन्त्र आसामिष्टकानां वर्चस्याः ऋतव्याः। इमाः इष्टकाः वर्चस्याः वर्तन्ते, इमाः इष्टकाः ऋतव्याः वर्तन्ते इति अत्र वाक्यमुच्यते। परन्तु प्रकृते साध्यं किं रूपद्वयं वर्चस्याः इत्येकम्, अपरञ्च ऋतव्याः इति। इमाः इष्टकाः वर्चस्याः वर्तन्ते, इमाः इष्टकाः ऋतव्याः वर्तन्ते। वर्चस्वान् उपधानः मन्त्रः, उपधानः मन्त्रः एतेषां यः वर्तते सः वर्चस्वान् वर्तते। अतः इमाः इष्टकाः वर्चस्याः वर्तन्ते। तर्हि वर्चस् अस्मिन् अस्ति इति विग्रहे वर्चस् इति शब्दात् मतुप् प्रत्ययः भवति। वर्चस्वान्, वर्चस्वत् इति शब्दः भवति। वर्चस्वान् इति प्रथमाविभक्तेः एकवचने सिद्धं भवति। वर्चस्वान् उपधानः मन्त्रः आसाम् इष्टकानाम् इति विग्रहे सति वर्चस्वत् इति प्रथमान्तात्, नाम सुप्रत्ययः भवति, तस्य लुक् भवति प्रथमान्तात्। तद्वानासाम् उपधानो मन्त्र इति इष्टकासु लुक् च मतोः इत्यनेन सूत्रेण मतुप् प्रत्ययः भवति। एतेन मतुप् प्रत्ययस्य लुक् भवति। वर्चस् इति शब्दात् यत् प्रत्ययः भवति वर्चस्य इति रूपं साध्यते। अदन्तलक्षणे टापि सति वर्चस्या इति रूपं भवति। तस्य प्रथमाविभक्तेः बहुवचने वर्चस्याः इति जायते। एवमेव साक्षात् ऋतव्याः। सम्यक्। ऋतुमान् उपधानः मन्त्रः आसाम् इष्टकानाम् इति विग्रहे सति ऋतुमत् इति शब्दः मतुबन्तः साध्यते। ऋतुमत् एतस्मात् यत् प्रत्ययः मतुपः च लुक् ऋतु यत् और गुणः वान्तोयि प्रत्ययः ऋतव्य अदन्तलक्षणे टापि ऋतव्या बहुवचने ऋतव्याः इति रूपं सिद्धं भवति। व्याख्याता किं कथयति अधुना इति पश्यामः। अत्र अस्ति कश्चन विचारः, किञ्चित् सुदीर्घः विचारः व्याख्यात्रा क्रियमाणः अस्ति। तं विचारं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। एवञ्च
अस्माकं क्रमे वैदिकीप्रक्रिया इति प्रकरणस्य चतुर्थस्य पाठस्य चतुर्थस्य अध्यायस्य द्वितीय एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।